तनय सत्वरं क्रीडने आगच्छ बहिः खेलामः। अहं गृहे एव खेलामि। किं खेलसि? एतस्मिन् चलभाषे वाहनक्रीडा पत्रक्रीडा इत्यादयः सर्वाः क्रीडाः सन्ति। क्रीडाङ्गणे गत्वा खेलनस्य आवश्यकता एव नास्ति। अहं न आगच्छामि। आवां गच्छावः। एतस्यां क्रीडायाम् एषः सैनिकः मृतः। अपरच मरणीय हे जितं मया सर्वे सैनिकाः मृताः। खेलः समाप्तः। अहं बुभुक्षिता अस्मि। तनये मम चलभाषे एतानि छायाचित्राणि पश्य। मातः पिज्जा पावभाजी इत्यादीनि खाद्यानि दृष्ट्वा लालयति मे मुखं। कृपया किमपि यच्छतु। चलभाषे दृष्टयित्वा खलु अधुना खाद्यपदार्थानाम् आवश्यकता एव नास्ति। अहं न यच्छामि। चलभाषे भोजनं दृष्ट्वा बुभुक्षा शान्ता कथं भवेत्? यदि एतत् सत्यं तर्हि कथं न जानासि यत् चलभाषे क्रीडित्वा व्यायामः न भवति, स्वास्थ्यरक्षणं न भवति। तर्हि किं चलभाषस्य उपयोगम् एव न करणीयम्? तथा न, आवश्यकतानुसारः योगः उपयोगः करणीयः, किन्तु अति सर्वत्र वर्जेत्। आं मातः, इतः परं चलभाषस्य योग्यम् उपयोगं करोमि। धन्यवादः।